श्री गणेशाय नमः अश्व श्री राम रक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषिः श्री देवता। सीता देवता अनुष्टुप सीता शक्तिः श्रीमद हनुमान कीलकम् श्री रामचन्द्रPrimitiveयधेजपे विनियोगः मतध्यानम् ध्याये दाजानुबाहुं दश धनुषम्बद्ध पद्मासनस्थम् पीतम् वासो वसानम् नव कमल दलस्परधिनेत्रम् प्रसन्नम् वामाङ्कारूढ सीता मुख कमल मिलल्लोचनम् मण्डलम् रामचन्द्रम् चलितम् रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरम् पुंसा महापातक नाशनम् ध्यात्वा लीलोत्पल श्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जडामुकुटमण्डितम् सीतूर्णधनुर्बाण पाणिम् रक्तम् चरान्तकम् स्वलीलया जगत् प्रातुर्वाविर्भूतमजम् विभुम् राम रक्षाम् पठे प्राज्ञा पा अग्निम् सर्वकामदा शिरोमे राघव पातु भालम् दशरथात्मजः कौसल्येयोदृशो पातु विश्वामित्रप्रियश्रुती घ्राणम् पातुमखत्राता मुखम् सौमित्रवत्सलः जिह्वा विध्याली पातु कण्ठम् भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेश कार्मुखः करो सीतापतिः पातु हृदयम् जामदग्न्यजित् मध्यम् पातु खर ध्वंसीनाभिम् जाम्बवदाश्रयः सुग्रीवेशकली पातु शक्तिने हनुमत् प्रभो ऊरूरघुत्तमः पातु रक्ष कुलविनाश कृत जामीषेतुकृत् पातु जङ्गे दश पादो विभीषण श्रीद पातु वा वपुः एताम् रामबलोपेताम् रक्षाय सुकृतिम् पठे स सुखी पुत्री विजयैर्वियी भवेत् पातालभूतलव्योम षड्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षिम् राम रामेति राम भद्रेति राम रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति जगज्जैरैकमन्त्रेण रामनाम्नाभिलक्षितम् यः कण्ठे धारये तस्य तरस्ता सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचं स्मरेत् अव्याताद्य सर्वत्र लभते जय मङ्गलम् आरिष्ठवान् यथा स्वप्ने राम रक्षामि माम्रहः तथा लिखितवान् प्रातः प्रबुद्धो बुध आरामकल्पवृक्षाणां आराम अभिराम श्रीलोकानाम् राम श्रीमान् सनप्रभो तरुणो रूप सम्पन्नो सुकुमारो महाबलो पुण्डरीक विशालाक्षो चीरकृष्णाञ्जिनाबरो फलमूलाचिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्यैतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानाम् श्रेष्ठो सर्वधनुष्मताम् रक्षकुलनिहन्तारोत्रायेतान्नो रघुत्तमो आत सज्ज धनुषा युष्प्रशापक्षाशुवन शङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणा तप्पति सदैव गच्छताम् सन्नः कवची खडगी चापबाणधरो युवा गच्छन् ममोरोऽकम् राम पातु स लक्ष्मणः रामो दाशरति शूरो लक्ष्मणा न चरोवरी काकुस्ता पुरुषा पूर्णा कौसल्येयो रघोत्तमः वेदान्तवेद्यो यज्ञेश पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान्न प्रमेय पराक्रमः एते यानि शपे नित्यम् अद्भक्तः श्रद्धयान्वितः अश्वमेधालम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दुर्वादल श्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति रामीर्जिवैर्न ते संसारिणो नरः रामम् लक्ष्मण पूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् तादृशम् करुणार्णवम् गुणनिधिवि प्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्धम् दशरथतनयम् शरामलम् शान्तमूर्तिम् वंदे लोका रघुतिलकम रवनारीमादराय रामचंद्राय राम राम वेदसे नाथाय सीताया पतए नम श्रीराम राम रघुनंदन राम राम भरताग्रज राम राम, राम, राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृहामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रभदे माता रामो मत्तितारा रामचंद्र स्वामी रामो मत्सखरा रामचंद्र सर्वस्व मे रामचंद्र दयालु नान्यम जाने नयव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तुजनकात्मजा पुरुतो माल्तिर्यस्य तम् वन्दे रघुनन्दनम् लोकाभिरामम् ग्राजीवनेत्रं राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरन्तम् श्रीरामचन्द्रम् शरणम् प्रपद्ये मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वा नरयूत शरणं श्रीरामदूतम् शरणम् प्रबध्ये पूजन्तम् राम रामेति मधुरम् मधुराक्षरम् शाका वन्दे वाल्ली कोकिलम् आपदापहरतारम् धातारम् सर्वसम्पदा लोकाभिरामम् श्रीरामम् भूयो भूयो न माम्यहम् भरजनम् भवबीजानाम् अर्जनम् सुख सम्पदा तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो रायमणिः सदा विजयते रामम् रमेशम् भजे रामेणायता निशाचरशरम् रामाय तस्मै नमः रामानास्ति परायणम् परतरम् रामस्य दासोष्ठम् रामे चित्तलयः सदा भवतु मे भो रामामुद्धर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनामलतुल्यम् राम नाम वरानरे इति श्रीबुध कौशिक विरचितम् श्री, श्री रक्षास्तोत्रसम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमसु जय रघुवीर समर्थ